श्री वाराही स्वरूप ध्यान श्लोक श्री वाराहीस्वरूपलि अश्वारूढ धूम्रवाराही अस्त्रवाराही सुमुखी वाराही, वाराही, अस्त्र वाराही, वाराही निग्रहवाराही स्वप्नवाराही वश्यवाराही किरातवाही लघुवाराही बृहद्वाराही ाहि वार्तालि रक्ताम्भोरुहकर्णिकोपरिगते शावाहसने संस्थिताम् मुण्डस्रक् परिराजमानहृदयाम् नीलाश्मसद्रोचिषम् हस्ताब्जैर्मुसलम् हलाभयवरान् भिव्रतीं सत्कुचाम् वार्तालीमरुणाम्बराम् त्रिनयनाम् वन्दे वराहाननाम् वार्ताली वाराही देव्यै नमः रक्तामश्वाधिरूढाम् शशिधरशकलाभद्धमौलीम् त्रिनेत्राम् पाशेनाभ्यः साध्याम् स्मरशरविवशाम् दक्षिणेनानयन्ती हस्तेनान्येन वेत्रं वरकनकमयं धारयन्तीं मनोज्ञाम् देवीं ध्यायेदजस्रम् कुचभरनमिताम् दिव्यहाराभिराम् अश्वारूढा वाराही धूम्रवर्णा च भक्षयन्ती रिपून् सदा मुनिसुरैर्वन्दिताम् धूम्ररूपिणी धूम्रवाराहि नमस्ते अस्त्रवाराहि वैरिप्राणापहारिणी गोकण्ठमिव शार्दूलो गजकण्ठं यता हरिः त्रिरूपपशून्हत्वा आशु मांसं च भक्षय वाराही त्वां सदा वन्दे वन्द्ये चास्त्र स्वरूपिणी अस्त्रवाराही देव्ये नमः सुमुखी वाराही गुञ्जा निर्मितहारभूषितकुचाम् सद्वैवनोल्लासिनीम् हस्ताभ्याम् नृकपालखड्गलतिके रम्ये मुदा रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभाम् ध्यायताम् ऋणाम् श्रीसुमुखीम् शवासनगताम् स्यो सर्वदा सम्पदः सुमुखी वाराही देव्ये नमः निग्रह निग्रहवाराहि विद्युद्रोचिर्हस्तपद्मैर्दधाना पाशम् शक्तिम् उद्घरम् चाङ्कुशम् च नेत्रोद्भूत्यैर्वितिर्होत्रैस्त्रिनेत्र वाराहीनशत्रुवर्गम् क्षीणोतु निग्रहवामः वाराही स्वप्नवाराहि मेघश्यामरुचिं मनोहरकुचां नेत्रत्रयोद्भासिताम् कोलास्याम् शशिशेखरामचलया दंष्ट्रातलेशोभिनीम् स्वकराम् स्वकराम्बुजैरसिलताम् चर्मासिपाशं सृणिम् वाराहीमनुचिन्तयेद्धयवरारूढाम् शुभालङ्कृतिम् स्वप्नवाराही देव्यै नमः वश्य वश्यवाराहि तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्षपक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणी कीर्तिधारिणी महासौभाग्यसन्धायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतं वश्यवाराही देव्यै नमः किरातवाराहि घोणीघर्घरनिस्वनाञ्चितमुखाम् कौटिल्यचिन्तां पराम् उग्राम् कालिमकालमेघपटलच्छन्नोरुतेजस्विनीम् क्रूराम् दीर्घविनील रोमपटलामश्रूयतामीश्वरीम् ध्यायेत्क्रोढमुखीम् त्रिलोकजननी मुग्रासिदण्डान्विता दण्डान्विता वाराही देव्यै नमः लघुवाराहि महार्णवे निपतितामुद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीम् मुसलासिलसद्घण्टाहलोद्यत्करपङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभां लघुवाराही देवतायै नमः बृहद्वाराहि ताम्बुजे प्रेतवरासनास्थमर्थोरुकामार्भटिकासनस्तां दंष्टोल्लसत्पोत्रिमुखारविन्दां कोटीरसञ्चिन्नहिमांशुरेखां हलं कपालं धदतीं कराभ्यां वामेतराभ्यां मुसलेष्टदौ च रक्ताम्बरां रक्तपटोत्तरीयां प्रवालकर्णाभरणां त्रिनेत्रां श्यामां समस्ताभरणं सृगाढ्यां वाराही संज्ञां प्रणमामि नित्यम् बृहद्वाराही देवतायै नमः महावाराहि प्रत्यग्रारुणसङ्काशपद्मान्तगर्भस्संस्थिताम् इन्द्रनीलमहातेजः प्रकाशाम् विश्वमातरम् कदम्बमुण्डमालाढ्याम् नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशेयार्धोरुकाम् चारुप्रवालमणिभूषणाम् दण्डेन मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरगणसत्कुचाम् महा वाराही देवताये नमः इति श्रीवाराहीस्वरूपध्यानश्लोकं सम्पूर्णम्